श्रीगणेशाय नमः। अथ श्री रुद्र कवच। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान्महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तिता। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेवकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता। सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तिता। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेवकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो लोभमोहान्महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तिता। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो लोभमोहान्महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम् अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम् अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान्महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तिता। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेवकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान्महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु। भैरव उवाच। वक्ष्यामि देवि कवचं मङ्गलं प्राणरक्षकम्। अहोरात्रं महादेव रक्षार्थं देवमण्डितम्। ॐ अस्य श्री महादेव कवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सौः बीजं रुद्राः देवता सर्वार्थसाधने विनियोगः। रुद्रो ममाग्रतः पातु पृष्ठतः पातु शङ्करः। कपर्दी दक्षिणे पातु वामपार्श्वे तथा हरः। शिवः शिरसि मां पातु ललाटे नीललोहितः। नेत्रं मे त्र्यम्बकः पातु बाहुयुग्मं महेश्वरः। हृदये च महादेव ईश्वरश्च तथोदरे। नाभौ कुक्षौ कटिस्थाने पादौ पातु महेश्वरः। सर्वं रक्षतु भूतेशः सर्वगात्राणि मे हरः। पाशं शूलं च दिव्यास्त्रं खड्गं वज्रं तथैव च। नमस्करोमि भूतेश रक्ष मां जगदीश्वर। पापेभ्यो नरकेभ्यश्च त्राहि मां भक्तवत्सल। जन्म मृत्युजरा व्याधि कामक्रोधादपि प्रभो। लोभमोहान् महादेव रक्ष मां त्रिदशेश्वर। त्वं गतिस्त्वं मतिश्चैव त्वं भूमिस्त्वं परायणः। कायेन मनसा वाचा त्वयि भक्तिर्दृढास्तु मे। इत्येतत् रुद्रकवचं पठनात् पापनाशनां महादेवप्रसादेन भैरवेन च कीर्तितां। न तस्य पापं देहेषु न भयं तस्य विद्यते। प्राप्नोति सुखमारोग्यं पुत्रमायुः प्रवर्धनां। पुत्रार्थी लभते पुत्रान् धनार्थी धनमाप्नुयात्। विद्यार्थी लभते विद्यां मोक्षार्थी मोक्षमेव च। व्याधितो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। ब्रह्महत्यादिपापं च पठनादेव नश्यति। श्री साम्ब सदाशिवार्पणमस्तु।